आ समए हो मुका जला चपन सद पै आउने न पर पानी वा फतिी पानी मगला वान बा पानी रति ुगवाने चलड़ देवा गङ्गा सरस्वतीरेवायोस् नर्म स्नापितो यतशान्ति प्रयच्छस्नानं समर्पयामि शुद्धो दपस्नानं समर्पयामि भगवाजे सुदति स्नारमचन्द्रिकरिणे चमकती चमकी भरी ने राखवाणी श्री नारायण लक्ष्मी जी पानी में चमकी भरी ने राखवाणी लक्ष्मी जी पानी में चमकी भरी ने राखवाणी मंत्र पूर्व थाय अपने पंचाम भगवान ने अर्पण करवा श्री नारायण ये पी लक्ष्मी जी जेवा चुख्ठू पानी भगवान ने चढ़ावा रीते भगवान ने अपने पांच बार पंचाम स्नान करीशू प्रथम क्रमेण वय स्ना शुति પરિવાર કે ભાઈ ભાઈ સ્નાન સમર્પયામિ ભગવાન પર પંચામૃત ચડાવવાનું પંચામૃત સ્નાન દેન ચોખ્ખું પાણી લક્ષ્મીજી દેવા ચડાવવાનું શુદ્ધો જગ સ્નાન સમર્પયામી શુદ્ધ જલ સમર્પયામિ ભગવાને બીજું સ્નાન કરાવીશું દહીં અંદર પંચામૃતમાં નાખેલું છે દહીંથી ભગવાનને સ્નાન કરાવતા હોય તેવું ભાવ કરવાનો પંચામૃતની ચમડી ભરીથી ભરીને રાખવાની લક્ષ્મીની પાણીની ચમડી ભરી રાખવાની ॐ श्रुतिपयसमो भोजमु व्रजनिवासिके स्वामितमसुभं जगतसन्निद सीकृताय जगपरोहिता कर्पितं दधियता कर्पितं दधि ગાય પરિવાર પ્રત્ય રખે દધી સ્નાનમ સમર્પયામિ દધી સ્નાનાં તેન શુદ્ધ ઉદકેન સ્નપયામિ શુદ્ધ જલમ સમર્પયામિ ભગવાને પંચામૃત ભગવાનને અર્પણ કરી દેવાનું ચોખ્ખું પાણી ભગવાનને દેવા લક્ષ્મીજીએ અર્પણ કરવાનું ત્રીજું સ્નાન છે ઘી જ પંચામૃતમાં નાખેલું છે પંચામૃતની ચમડી ફરીથી ભરીને શ્રી નારાયણે રાખવાની લક્ષ્મીજી પાણીની ચમડી ભરી રાખવાની અથ ઘર સ્નાનમ ीरोकीया सम समृशा विष्णुदेवता जनपुणीयता परतिनम्रतम् उदरैव परतिनमग्रता जनपुण्यता

you Yeah yeah. 10% رکھاني جمنا کدي سيپر رنگا جمنا کدي کا اوري پشي سئ جاگا ک اسي خري سي لئي اگا ک کلس خري تي اگا لاوا کري سي اگا لاوا ين ترن وار کرو تري بدا وي جگن ميں وي شتور ہو پانا ناديه پرتو درماڻي داني

ओं वाराह स्वाह सर्गान स्वाह लूकिकाय ना न स्वाह ओ संीण स्वाह एम भाग स्वाह कालिकाय नहा चर्चिए न स्वाह यक्षिणेन व्वाह नितायन स्वाह लिप्तकाय नम स्वाह नीलाकाय नवाह एक गंष्टा नम स्वाह ऐरावताय नहादिग्राए न स्वाहा स्वाहा

स्वाह अषद नमस्वा एकदशरुत्रे नमस्वा द्वादशादी थथेभ्यो नमस्वास्थिभ्या नमस्वा सैतृक विश्वभ्योदेवेद्यो नमस्वाक्षेप्यो नम स्वाह भूतनागेभ्यो नम स्वाह ओं सुगंधर्वेभ्यो नम स्वाह गंधर्वापुर्य नमस्वाह नकंदय नम स्वाह नंदीश्वराय नम स्वाह श्रीमहाक्यां नम स्वाह दक्षाधि सप्तणेब्यो नम स्वाह

ीं शुक्राय नमः स्वाहा ॐ निराञ्जनसमाभासी पुत्रं जमानयं शाकानुभूतं तं नवमि शनेश्वरं शनेश्चराय नमः स्वाहा मोहकायं महाबीयं चन्द्रादित्यं सहिताश्रदूतं चन्द्राहो प्रणवाम्यहं ग्राहवे नमः स्वाहा ॐ प्लसंपुष्टासनतारकागरपश्च रुद्रौद्रात्मक गौरं तं वेतो गृणवाम्यहं हितुवे नमः स्वाहा द्वया काव्य कविभो संरञ्जपरिधिं जनान मा सन्ना पात्रम् झरयन्त देवाः पुनस्त्वा विष्णु नतु नम देजस प्रभो ब्रह्मोवाच तम स्वाहा तम स्वधे वास्तविक सुधाक्षर प्रकामता निति यान उचारिया विशेषतमे सत्यासावी जननी पदा वै दिए विश्व

महादेवी महासुरे प्रकृतिसन्दसर्वस्य मुनत्रय विभाविनी कालरात्रिर्महारात्रिमोहदात्रिश्च दारुणा तं श्रीतमेश्वरीस्तुरे तममुद्रबोद्धदक्षिणा नद्यापुष्टिधाे तंशां तम दीक्षां त्रिदेव च षडिनि शूलिनी घोरा रजिनी च गदिनी तथा चापिनी चाकिनीण कुशुण्डी प्रिरायुधा सोमिया सोमिया बड़ा सेश सोमिया देश की परा परानाम परमा सुनिवा परमेश्वरी ये चिंतित पति दवस्तु सदस्य बनाम किरादन के तस्य सर्वस्य यासत्ति सातम के सुनिये सेशदा ये यात व्यान जग सरस्ता जगत बात कृष्णस्तु तु महेश्वर विष्णुशरीनग्रहण मोहमीशान एव च कालितास्त्रीयस्वान् कुमशक्तिमान्धवे सामित्तं प्रभावैश्वरे हृदारे संस्कृता मोह एतौ गुदाकृ असुरौ मधुपेटवो ुक्षः यत्कर्म यदितं यद्वान् निहाकर यदिवान् श्रेष्ठं सहृतम् दर्हो